शास्त्री तृतीय वर्षे प्रतिष्ठायां दशम पत्रे किरातार्जुनीय महाकाव्यस्य प्रथम सर्गस्य आदितः 10 श्लोकाः भवद्भिः पठनीयाः सन्ति। किरातार्जुनीयं महाकाव्यं वर्तते। अस्य लेखकः भारविः अस्ति। अस्मिन् महाकाव्ये नायकः वर्तते अर्जुनः, प्रतिनायकः वर्तते किरातवेषधारी भगवान् शिवः। महाभारतस्य वनपर्वणि कथा वर्तते यत् अर्जुनः भगवतः शिवात् पाशुपतास्त्रं प्राप्तुं तपः करोति। भगवान् शिवः किरातवेषं विधाय अर्जुनेन साकं महद् युद्धं करोति। अन्ते शिवः प्रसन्नः भवति। तस्मै पाशुपतास्त्रं प्रयच्छति च। किरात शब्देन यत्र किरातवेषधारी भगवान् शिवः ज्ञातव्यः। तो किरातश्च अर्जुनश्च इति किरातार्जुनौ द्वन्द्वसमासः वर्तते। ततः छ प्रत्ययः कृतः वर्तते। तदधिकृत्य कृते ग्रन्थे इति सूत्रेण किरातार्जुनौ अधिकृत्य कृतं काव्यं किरातार्जुनीयम् अस्ति। तत्र प्रथम सर्गे वर्णितम् अस्ति यत् द्वैत नामके वने वनवास काले युधिष्ठिरः निवसति। स दुर्योधनस्य शासन पद्धतिं ज्ञातुम् एकं वनेचरं गुप्तचर रूपेण प्रेषयति। स वनेचरः ब्रह्मचारी रूपं कृत्वा दुर्योधनस्य राज्यं प्रविशति। दुर्योधनस्य शासन पद्धतिं समग्र रूपेण जानाति। पुनश्च स वनेचरः द्वैतवने युधिष्ठिरस्य समीपम् आगच्छति। स तत्र दुर्योधनस्य शासन पद्धतिं वर्णयति। युधिष्ठिरात् पुरस्कारं लब्ध्वा स गच्छति। ततः द्रौपदी क्रुद्धा भवति। सा युधिष्ठिरं दुर्योधनस्य उपरि आक्रमणं कर्तुं प्रेरयति। ओजस्विन्या वाण्या
युधिष्ठिरं प्रोत्साहयति। इदानीमेव दुर्योधनः जेतव्यः। 13 वर्षेभ्यः अनन्तरं मन्ये स राज्यं न दास्यति इति। एवं किरातार्जुनीय महाकाव्यस्य प्रथमे सर्गे वनेचरस्य युधिष्ठिरं प्रति याः उक्तयः सन्ति ताः वर्णिताः सन्ति। एवं वनेचरे गते द्रौपद्याः युधिष्ठिरं प्रति याः उक्तयः सन्ति ताः सर्वाः वर्णिताः सन्ति। इत्थं युधिष्ठिरं प्रति वनेचरस्य उक्तिः, युधिष्ठिरं प्रति द्रौपद्याश्च उक्तिः, एतद्द्वयं मुख्यरूपेण अत्र प्रतिपाद्यं विद्यते। अत्र प्रथम सर्गे प्रथमः श्लोकः वर्तते। श्रियः कुरूणामधिपस्य पालनीं प्रजासु वृत्तिं यमयुङ्क्तवेदितुं सवर्णिलिङ्गी विदितः समाययौ युधिष्ठिरं द्वैतवने वनेचरः। अत्र श्लोके क्रियापदम् अयुङ्क्त इति वर्तते। पुनः समाययौ इति पदं वर्तते। एवं यह द्वे क्रिये स्तः। समाययौ अत्र समुपसर्गः आङ् उपसर्गः या प्रापणे धातुः अस्ति याति यातः यान्ति इति लट् लकारे रूपाणि भवन्ति। या धातोः लिट् लकारे प्रथम पुरुषस्य एकवचने रूपं भवति ययौ। ययौ इत्यस्य अर्थः वर्तते गतवान् किल, जगाम। किन्तु आययौ इति कथनेन आगतवान्, आगच्छत् किल इति अर्थः भवति। सम उपसर्गः वर्तते तर्हि सम्यक् रूपेण आगतवान्। वनेचरस्य आगमने सम्यक्त्वं वर्तते। दुर्योधन शासन पद्धतेः समग्र रूपेण ज्ञानम्। तदेव बिना ज्ञात्वा ज्ञानं विना यदि स आगच्छेत् तर्हि तस्य आगमनं व्यर्थं भवेत्। किन्तु वनेचरः यस्मै कार्याय नियुक्तः तत्सर्वं कार्यं कृत्वा वनेचरः निवृत्तः। अतः तस्य समागमनं सार्थकम् अस्ति। सम्यक्त्वं तत्र वर्तते। आगमने सफलम आगमनम तस्य जातम्। तो सम्यक रूपेण आगतवान् समाययौ। कः समाययौ तर्हि कर्तृवाचकं पदं वर्तते वनेचरः।
वनेजः चरति विचरति स वनेचरः वर्तते। वनेचरः इति वनवासी जाति विशेषः अस्ति। स जाति विशेषः वनेचरः। वनेचरस्य अनेके भेदाः सन्ति, यथा किरातः, शबरः, पुलिन्दः। एते भेदाः सन्ति। वनेचर शब्दस्य अर्थः किरातः ग्राह्यः। अमरकोशे उक्तं वर्तते भेदाः किरात शबर पुलिन्दाः म्लेच्छजातयः इति। वने इति सप्तम्यन्तम् उपपदं वर्तते। ततः चरेष्टः इति चर धातोः ट प्रत्ययः भवति। वने चरति इति वनेचरः। अत्र चर धातुना वने इति उपपदस्य समासः अस्ति। तर्हि समासे विभक्तेः लुक् भवति इति भवन्तः जानन्ति सुपो धातु प्रातिपदिकयोः इति सूत्रेण। तर्हि वनचरः इति भवेत्। किन्तु अत्र वनेचर इत्यत्र सप्तम्याः लुक् न जातः। तत्र सूत्रम् अस्ति तत्पुरुषे कृति बहुलम्। कृदन्ते शब्दे परे तत्पुरुष समासे सप्तम्याः लुक् बहुलं भवति, विकल्पेन भवति। क्वचित् भवति, क्वचित् विकल्पेन लुक् भवति, क्वचित् नित्यं लुक् भवति। एवं वनेचरः इत्यत्र कः प्रत्ययः? तच्चरेष्टः इति सूत्रेण ट प्रत्ययः। सप्तम्याः अलुक् केन सूत्रेण? तत्पुरुषस्य कृति बहुलम् इति सूत्रेण अलुक् जातः। तो वनेचरः अस्ति, किरातः अस्ति। स किरातः समाययौ, आगतवान्। वनेचरः इति कर्तृपदं वर्तते। स वनेचरः कीदृशः अस्ति? तर्हि तस्य विशेषणानि दीयन्ते। कः वनेचरः? तर्हि अस्ति वर्णिलिङ्गी। वर्ण शब्दात् इनि प्रत्ययः यत्र भवति। पृथक् सूत्रं वर्तते वर्णाद् ब्रह्मचारिणी। यदि ब्रह्मचारी अर्थः बोधनीयः भवति तदा वर्ण शब्दात् इनि प्रत्ययः कर्तव्यः। मल्लिनाथेन उच्यते इनि प्रत्ययेन प्राशस्त्य रूपः अपि अर्थः बोध्यते। अतः वर्णी शब्दस्य अर्थः विग्रहः भवति। प्रशस्तः अस्ति वर्णः यस्य स वर्णी ब्रह्मचारी। वर्णिन् इति नकारान्तः शब्दः वर्तते। नकारान्तः शब्दः वर्णिन् अस्ति। तो वर्णी
ब्रह्मचारी प्रशस्तः वर्णः यस्य स ब्रह्मचारी अस्ति। ब्रह्मचारिणः स्वरूपम् उक्तं वर्तते। ब्रह्मचारी कः अस्ति? यः ब्रह्मचर्यं करोति। ब्रह्मचर्यं किं वर्तते? अष्टविध मैथुनस्य परिवर्जनम त्यागः ब्रह्मचर्यम उच्यते। मैथुनम अष्टविधम भवति। यदि कश्चित् कस्याश्चित् नायिकायाः स्मरणं करोति तो स्मरणम् अपि मैथुनं वर्तते। स्त्रियाः कीर्तनं तद्गुणस्य कथनम् अपि मैथुनं भवति। तया सह केलिः क्रीडा, स्त्रियाः प्रेक्षणं, स्त्रिया सह गुप्तभाषणं, स्त्री विषयकः संकल्पः, स्त्री विषयकः निश्चयः, स्त्रिया सह क्रियानिर्वृत्तिः, तस्याः स्पर्शादिः क्रिया भवति तत्क्रियायाः संपादनम्। एतत् अष्टांगं मैथुनम् उच्यते। मैथुनस्य अष्टौ अंगानि कानि सन्ति? स्मरणं, कीर्तनं, केलिः, प्रेक्षणं, गुह्यभाषणं, संकल्पः, अध्यवसायः, क्रियानिर्वृत्तिश्च। तो एतन् मैथुनमष्टांगं प्रवदन्ति मनीषिणः। एतद् विपरीतं कदाचिदपि स्त्रियाः न स्मरणं, न तद्विषये कथनं, न तया सह क्रीडा, न दर्शनं, न गुह्यभाषणं, न तद्विषयकः संकल्पः, न तद्विषयकः अध्यवसायः, न तया सह क्रिया निष्पत्तिः। एतत् उच्यते ब्रह्मचर्यम्। तो एतत् ब्रह्मचर्यं यः पालयति स अस्ति ब्रह्मचारी। और ब्रह्मचारी इत्यस्य कृते अत्र वर्णी शब्दः प्रयुज्यते। तो वर्णिनः लिंगं भवति चिह्नं। कथं ज्ञातुं शक्यते कि अयं ब्रह्मचारी? तो ब्रह्मचारिणः चिह्नं भवति। स जटां धारयति, हस्ते दण्डं धारयति, पलाशस्य दण्डं धारयति, खादिरस्य वा दण्डं धारयति। एवं जटा दण्ड धारणादि ब्रह्मचारिणः चिह्नं वर्तते। तो वर्णिनः लिंगं वर्णिलिंगम्। एवं षष्ठी तत्पुरुष समासः भवति वर्णिलिंगम्। ब्रह्मचारिणः चिह्नं जटादि। तद वर्णिलिंगम् अस्ति अस्य इति वर्णिलिंगी। यह ब्रह्मचारिणः चिह्नं धारयति। यह वस्तुतः ब्रह्मचारी नास्ति, किंतु ब्रह्मचारिणः चिह्नं धारयति। तो अयं वनेचरः यः आसीत् स ब्रह्मचारिणः चिह्नं धृत्वा जटादि धृत्वा दुर्योधनस्य राजसभां राज्यं गतवान्। येन कश्चिदपि तं न ज्ञातुं शक्तवान् यत् अयं युधिष्ठिरस्य गुप्तचरः वर्तते। तर्हि एवं अर्थः भवति वर्णिलिंगी ब्रह्मचारी वेशधारी वनेचरः समाययौ। कीदृशः वनेचरः? तो विदितः।
अत्र विदज्ञाने धातुः अस्ति, तस्मात् त प्रत्ययः अस्ति। तो विद धातुः सकर्मकः अस्ति, यतोहि यस्य कर्म भवति, यथा रामः वेत्ति, वेदं वेत्ति, व्याकरणं वेत्ति, तो विद धातुः सकर्मकः अस्ति। सकर्मक धातोः त प्रत्ययः कर्तरी न भवति, भावे भवति अथवा कर्मणि भवति। तो विदितः इत्यस्य अर्थः ज्ञातः भवेत्, किंतु यदि ज्ञातः अर्थः क्रियते तर्हि स अर्थः सोऽर्थः अत्र न संगच्छते। केन ज्ञातः? तो यदि ज्ञातः एव स वनेचरः तर्हि कथं स गुप्तचरः वर्तते। अतः यत्र विद धातोः भावे त प्रत्ययः कर्तव्यः। तो विदितम्, विदित शब्दस्य अर्थः भविष्यति ज्ञानम्, और विदित शब्दात् पुनः मत्वर्थीयः अच प्रत्ययः कर्तव्यः। मतु प्रत्ययस्य अर्थे अच प्रत्ययः भवति। अर्ष आदिभ्यः अच इति सूत्रेण। तो विदितम् अस्ति अस्य इति विदितः, ज्ञानम् अस्ति यस्य सः, यस्य वनेचरस्य दुर्योधन राज्य पद्धति विषयकं ज्ञानं वर्तते। तर्हि विदित शब्दस्य अत्र अर्थः ज्ञानवान् इति अर्थः कर्तुं शक्यते कि ज्ञानवान् ज्ञानी। विदितः इत्यस्य अर्थः ज्ञातः नास्ति। तो ज्ञानवान् स वनेचरः, वर्णिलिंगी वनेचरः, समाययौ सम्यक रूपेण आगतवान्। अथवा विदित शब्दः यः वर्तते तत्र कर्मणि एव त प्रत्ययः स्वीकरणीयः। अत्र कर्मगतं विदितत्वं कर्तरी वनेचरे आरोपितम् अस्ति। आरोप्य उक्तम् कि विदितः, वस्तुतः स विदितः नास्ति। विदितः तु विषयः भवति, किंतु विषय धर्मः यः विदितत्वं वर्तते तस्य आरोपः वनेचरे कृत्वा विदितः इति शब्दः प्रयुक्तः इत्यपि अर्थः मल्लिनाथेन स्वघंटापथ नामिकायां टीकायां कृतः। यद अस्तु ज्ञानवान् इत्येव अर्थः फलितः भवति। तर्हि ज्ञानवान् वर्णिलिंगी वनेचरः ययौ कं प्रति ययौ तो युधिष्ठिरम्। युधिष्ठिरः यः वर्तते उत्तम पांडवः, पांडवेषु ज्येष्ठः युधिष्ठिरः तम्। पांडवेषु ज्येष्ठस्य नाम अस्ति युधिष्ठिरः। युधि यः स्थिरः भवति, युद्धे यः स्थिरः भवति स युधिष्ठिरः।
इति नाम्नः योगार्थः वर्तते। युध इति धकारान्तः शब्दः वर्तते। धकारान्तः शब्दः अस्ति युध। युध युधौ युधः युधि इति सप्तम्याः एकवचनम्। अत्र युधि स्थिरः इति शब्दः अस्ति। अत्र स्थिर शब्दः यः वर्तते तस्य सकारस्य मूर्धन्य शकारः भवति गवि युधिभ्यां स्थिरः इति सूत्रेण। गवि शब्दात् युधि शब्दात् परः यदि स्थिर शब्दः भवति तर्हि तस्य दन्त्य सकारस्य स्थाने शकारः भवति, मूर्धन्य शकारः भवति। और शकारे जाते पुनः स्टुनाष्टु प्रवर्तते तदा युधिष्ठिरः इति भवति। अत्र समासे सत्यपि सप्तम्याः लुक् न जातः, यतो हि हलदन्तात् सप्तम्याः इति सूत्रं वर्तते। हलन्तात् यदि सप्तमी भवति और संज्ञा अर्थः भवति हलदन्तात् हलदन्तात् सप्तम्याः संज्ञायाम् इति वर्तते। तो युध इति हल वर्तते, ततः सप्तमी वर्तते, संज्ञा वर्तते, युधिष्ठिर इति नाम वर्तते। यतः अत्र मूर्धन्यादेशः अपि जातः एवं च सप्तम्याः अलुक् जातः। केन सूत्रेण? तो हलदन्तात् सप्तम्याः संज्ञायाम् इति सूत्रेण सप्तम्याः अलुक् जातः, लोपः न जातः। अन्यथा सुपो धातु प्रातिपदिकयोः इति सूत्रेण लोपः भवेत्। युधिष्ठिरः उच्यते यतः स युधि। युद्धं किं भवति? महाभारत युद्धे तु वस्तुतः युधिष्ठिरः स्थिरः न आसीत्। कर्णादिना सह युद्धे स पराङ्मुखः पराजितः अपि अभवत्। किन्तु वस्तुतः जीवने युद्धं भवति सुखस्य दुःखस्य, रागस्य द्वेषस्य। तर्हि शोकमोहादयः ये शत्रवः सन्ति ते जीवनरूपे युद्धे तं पराजेतुं न शक्तवन्तः। शोकमोहादीनां सुखदुःखादीनां परस्परं यत् द्वन्द्वं वर्तते, युद्धं वर्तते, तत्र युद्धे अयं स्थिरः भवति। अयं शोकेन आकुलः न भवति, एवं सुखेन अतीव दर्पितः न भवति, दर्पयुक्तः न भवति। समान रूपेण स्थितप्रज्ञः युधिष्ठिरः तिष्ठति। स्थितप्रज्ञः स भवति यः माने अपमाने सुखे दुखे च समाना यस्य प्रज्ञा भवति स स्थितप्रज्ञः उच्यते। तो युधिष्ठिर शब्दस्य अर्थः वर्तते युधि स्थिरः शोकमोहादिभिः कदाचिदपि न अभिभूतः, शोकमोहादि वर्जितः। तो युधिष्ठिरं स समाययौ। कः वनेचरः? तो सः इत्यनेन आकांक्षा उच्यते। कः वनेचरः? यः युधिष्ठिरं समाययौ। तर्हि अस्ति यम अयुन्त। यम नियुक्तवान् इति पद्यस्य पूर्वार्धे वर्तते। अद्य पद्यस्य उत्तरार्धम् एव भवद्भिः यत्र
पठनीयम्। उत्तरार्धः ज्ञातव्यः अत्र। कुत्र कुत्र बने चरः समाययौ तद्वैत बने। युधिष्ठिरः यस्मिन् वने निवसति स्म तस्य वनस्य नाम अस्ति द्वैतम। द्वैत नाम के बने। तद् वनं द्वाभ्याम ईतम आसीत्। तद्वाभ्याम ईतम द्वैतम। द्वैतम एव द्वाभ्याम ईतम द्वितम भवति और द्वितम एव द्वैतम स्वार्थे अनप्रत्ययः। अत्र द्वाभ्याम ईतम द्वितम यदि विग्रह क्रियते तो अयमपि विग्रह भवति, किंतु अस्य विपरीतः अर्थः भवति। द्विशब्देन सुख दुःखे मानापमानौ इति विरोधिनौ पदार्थौ गृह्येते। तर्हि अर्थः भविष्यति सुख दुःखाभ्याम ईतम जत आसीत् युक्तम जत व्याप्तम यत आसीत्, किंतु अयम अर्थः समीचीनः नास्ति। तर्हि विग्रह कर्तव्यः। द्वे ईते यस्मात्। यस्मात् बनात् द्वे ईते अर्थात सुख दुःखे गते मानापमानौ गतौ विरोधिनौ जौ पदार्थौ तौ यस्मिन् बने न अस्तः तादृशं पवित्रं वनं तत् आसीत् यत्र द्वन्द्वभूताः सुख दुःख शोक मोहादयः ये पदार्थाः ते तत्र न बाधन्ते स्म। अतः लिखितं वर्तते शोक मोहादि वर्जितं यत् वनम्। यस्मिन् वने आगमने सति आगन्तुः आगमनकर्तुः शोक मोहादयः न भवन्ति तद् वनं द्वैतं वर्तते। तद्द्वे गते यस्मात् तत् द्वितम और द्वितम एव द्वैतम। पुनः द्वित शब्दात् अणप्रत्ययः स्वार्थे कर्तव्यः। अतः द्वैत नाम के बने तस्सः यः युधिष्ठिरेण नियुक्तः स वर्णिलिंगी। वर्णिनः ब्रह्मचारिणः लिंगम अस्ति अस्य इति वर्णिलिंगी। विदितः ज्ञानवान् वनेचरः द्वैतवने द्वैत नाम के वने युधिष्ठिरं प्रति ययौ संप्राप्तः। एवं अस्य प्रथमपद्यस्य उत्तरार्धः अत्र भवद्भिः ज्ञातः ज्ञातव्यः। पूर्वार्धः पुनः पश्चात् प्रतिपादयिष्यते।